ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। वागर्थाविव संपृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ओम आई उण रिलक ए ओंग आई औच हय वरट लण न्यमंग ननम झपै घड दश जब गड दश ख प छठत छठतौ कपै शश सर हल इति माहेश्वराणि सूत्राणि। नमस्ते। नमस्ते। गत त्रिषु वा चतुर्षु वर्गेषु मम मनसि आसीत् कांश्चन भगवद्गीता काश्चन भगवद्गीताश्लोकाः पठामः इति परिशीलं कुर्मः इति मनसि इच्छा आसीत्, किन्तु इदानीम् अद्य किं कुर्मः, भगवद्गीता श्लोकानां परिशीलनं कुर्मः। तृतीये अध्याये वयं दशमं श्लोकं पर्यन्तं कृतवन्तः, दशमं श्लोकं पर्यन्तं। सहयज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वं येन येषवोस्त्विष्व इष्टकामधुक् इति। अनन्तरम् इदानीं प्रायः एकादश श्लोकम् आरभ्य वयं परिशीलनं कुर्मः। तत्र ये ये विषयाः वयं जानीमः तेषां प्रयोगं कुर्मः, यथा अन्वयरचना, तत्र नूतनविषयाः सन्ति, सन्धिविषयाः इदानीं जानीमः, अनन्तरं क्रियापदानां रूपाणि, अनन्तरं सुबन्तानां रूपाणि इत्यादि वयं कुर्मः अद्य। श्रूयते वा? श्रूयते। अस्तु, अस्तु, मम सङ्गणकचित्रं दृश्यते वा? अस्तु, भाग्य पठतु।
देवान भावयतानेना ते भावा ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ प्रथमं किं कुर्मः देवान देवान भावयतानेन आवयतानेन इज दैट वन वर्ड नास्ति अनेन भावयतान एन भावयतान एन देवान भावयतान एन नो भावयतान एन अनेन इति अस्ति अनेन ओके अनेन इति अस्ति अतः भावयत अनेन भावयत अनेन ओके ते देवाः भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ परम् अवाप्स्यथ अवाप्स्यथ सम्यक् अनन्तरं विश्लेषण अत्र सामान्य अर्थः अस्ति सामान्य अर्थः अत्र किं तत्र भगवान् श्रीकृष्णः वदति अर्जुनम् उद्दिश्य यज्ञः अस्ति यज्ञेन यज्ञेन भवान् देवान् प्रार्थयतु पुनः ते देवाः भवतः जनान् भावयन्ति इति परस्परम् एवं करोति चेत् भवान् परमपुरुषार्थम् आप्नुवन्ति इति तत्र सामान्य अर्थः अस्ति अत्र वदतु अग्रे हैवर् महोदय वाक्य सामान्य अर्थः वाक्यविश्लेषणं वाक्यविश्लेषणं अथवा संस्कृतभारतीपुस्तके पदपरिचयः पदपरिचयः सम्यक् देवान् देवान् तत्र अधिपदिकं देव द्वितीया विभक्तिः बहुवचनम् अकारान्त पुल्लिङ्गशब्दः भावयत् भू धातुः णिच् लोट् मध्यम बहुवचनम् भू णिच् लोट् भू णिच् लोट् भू णिच् लोट् ओ भवति भावयत् भावयति ओके णिच् भावि भू णिच् इत्युक्ते भावि धातोः धातु भावि धातु तस्य मध्यम पुरुष बहुवचन लोट् लकारः लोट् मध्यम पुरुषः बहुवचनं बहुवचनं सम्यक् बहुवचनं अनन्तरं कर्तरिप्रयोगः एव खलु कर्तरि कर्तरि परस्मैपदि एव कर्तरि कर्तरिप्रयोगः परस्मैपदि लोट् मध्यमपुरुषः बहुवचनं सम्यक् अनेन
इदं तृतीय एकवचनं तृतीय एकवचनं तृतीय एकवचनं इदं इदं शब्दस्य रूपाणि कानि लिंगं किम् लिंगम अत्र अत्र यत्र यज्ञः यज्ञः इति अस्ति तस्य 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 विशेषण शब्द एव अनेन यज्ञेन इति यज्ञः इति पुल्लिंग शब्दः अस्तु तर्हि पुल्लिंगे अस्तु इदं शब्दस्य पुल्लिंग रूपाणि अयम् इमौ इमे इमं इमौ इमान अनेन अथवा येनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः अस्य अनयोः येषां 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 अस्मिन् अनयोः येषु येषु वा येषु वा येषु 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 क्षम्यतां येषु येषु बहु सम्यक् वाव् तत्र तत्र पर्यायशब्दाः अपि सन्ति तत्र के ते के अनेन एनेन इति रूपद्वयेन अपि च अनयोः एन एतयोः न अस्तु अयम् इमौ इमे इमम् एनम् इमम् एनम् तत्रापि पर्यायरूपम् अस्ति इमम् एनम् अनन्तरम् अनेन एनेन तृतीयविभक्ति एकवचनम् अनेन एनेन अनन्तरं षष्टिरूपम् अस्य अस्य अनयोः एनयोः अनयोः एनयोः अस्य किमपि रूपं नास्ति खलु अस्य एव अस्य एव अस्ति सम्यक् अनयोः एनयोः षष्ठी वा सप्तमी वा सम्यक् तत्र तत्र तृतीयविभक्ति अपि अस्ति खलु अनेन एनेन अनयोः एनयोः तत्र किमपि पर्यायरूपाः न सन्ति वा Just for the pullinga form, these are the alternates. Napumsake. Imam, imau. Strilinga, right? Iman, dvitiya vibhakti. Tatra, yenam, yenau, yenan. Yenam, yenau, yenan. Shruyate va? Yenam. Imam, imau, iman, dvitiya vibhakti. Tatra, pariyaya rupani santi. एनम् एनौ एनान् इति एनम् एनौ एनान् अत्र लिखामि पश्यतु अयम् इमौ इमे इमं एनम् इमौ एनौ अनन्तरम् इमान् देन् अनेन आभ्यां एभिः इस् आभिः इस् अनेन एनेन एनेन आभ्यां एभिः एभिः ओके so anena abhyam not abhihi it's abhihi in both abhihi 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 is in strilinga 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 rupani kani strilinga rupani ime yam yam vadatu mohini vadatu ima
यम यम इमे इमाः इमाः सम्यक् इमाम इमाम इमाः इमाः मोहिनया अनया इति वक्तव्यम् मोहिनया मास्तु मोहिन्या अस्याः आभ्याम् आभ्यः देन इट वुड बी अस्याः अनयोः आसाम सम्यक् एंड देन इट वुड बी अस्याम अनयोः आसु अनयोः आसु तत्रपि अनयोः एनयोः इति पर्यायरूपम् अस्ति ड्यूअल फॉर्म्स द्विवचने इमम इमाम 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 एनाम इमाम एनाम इमाम और एनाम इमाम एनाम अनंतरम इमे इमे एने एने इमे एने एने एंड इमाम एना इमा हा एना सफेक इमाम So here also the other form is only used in a particular context. I think that we have to understand. Atra. Atra yatha enam asti chet. Enam balakam dhanam yachatu iti samyak nasti. Balakah asti balakasya namah ramah enam balakam dhanam dadatu. So there should be a context before using enam enaya enayoho. I think that is the rule. Context, I think even then, so you have to use imam first before using enam. Exactly, yeah. So that is also important. So I think, so you, once you know who you are referring to, kaha. Can you explain that? No, come, once you refer to the person, then you can use anaya balake na saha gachatu. Once you refer to the boy, then you can say anaya balakena anena balakena gachatu kshamyatam. So once you refer to the person, using in any vibhakti that in context any vibhakti should be there. Using idam pratipadika. Using idam. Once you must use idam, then you can use this optional words. So once use idam, so imam balakam pashyatu. अनन्तरम् इमं बालकं पश्यतु अनन्तरम् अस्मै अथवा एनेन सह गच्छतु एनेन बालकेन सह गच्छतु मन्दिरं गच्छामः एनेन इति सो फर्स्ट इदं फॉर्म मस्ट बी यूज्ड देन ए पर्याय रूपं कैन बी यूज्ड देयर इज अ रूल इन ऑल दैट देयर इज अ रूल टू रिमेंबर दैट बट आई थिंक दैट्स द वे इट इज But is it wrong to continue? Is it wrong to continue to use idam shabdam, or you know, it's okay, but this is the right. After establishing something with idam shabdam, is it okay to continue to use idam shabdam to refer? Yeah, I mean, this is the rule is that this optional form should be used after the main idam form is used. That is the rule. So beyond that. I don't recall any specific rules. Astu agre gachamaha.
सजीव महोदय ते सह शब्द पुल्लिंग सह ते तौ सह शब्द प्रातिपदिकं तद् तद् शब्द तद् शब्दं तद् शब्द दकारान्तं दकारान्तं वा तकारान्तं वा दकारान्तं दकारान्तं या तद् शब्दं दकारान्तं तद् शब्दं पुल्लिङ्गशब्दं सः तौ ते बहुवचनं तृतीय प्रथमपुरुषे बहुवचनं बहुवचनं सम्यक् देवाः अपि सेम् देवशब्द देवशब्दं पुल्लिङ्गं प्रथमपुरुष बहुवचनं भावयन्तु भावयन्तु भावयतु भावयन्तु लोट् लोट् लकारः लोट् लकार प्रथमपुरुष बहुवचनं भावि भावि खलु भावनिच् लोट् वः इस् अयं लोट् अनन्तरं किं प्रथमपुरुष बहुवचनं बहुवचनं प्रथमपुरुष बहुवचनं वह इज फॉर अहम अहम शब्द संदीप महोदय युष्मत् शब्द वह द्वितीय विभक्ति युष्मानस्य पर्याय शब्द अस्ति युष्मत् शब्द द्वितीय विभक्ति बहुवचन युष्मत् अस्मत् युष्मत् अस्मत् युष्मत् युष्मत् अस्मद् अस्ति चेत् नः इति भवति युष्मत् युष्मद् शब्दस्य रूपाणि कानि त्वं युवां यूयं त्वां युवां युष्मान् त्वया युवाभ्यां युष्माभिः त्वया तुभ्यं युवाभ्यां तुभ्यं तुभ्यं युवाभ्यां युष्मभ्यं युष्मभ्यं युष्मभ्यम् अस्मभ्यं युष्मभ्यं तदनन्तरं त्वत् युवाभ्यां युष्मत् तव तव युवयोः युवयोः युष्माकं युष्माकं त्वयि युवयोः युष्मासु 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 सम्यक् इदानीं पर्यायशब्दः त्वं युवां यूयं अनन्तरं युष्मान् वः युष्मान् वः अनन्तरं तृतीया विभक्ति स्वया तृतीया तत्र किमपि पर्यायशब्दः नास्ति चतुर्थी अनन्तरं चतुर्थी किं भाग्य ते वां वः सम्यक् तुभ्यं ते नमस्ते इति वयं वदामः खलु
नमस्तुभ्यं नमस्तुभ्यं नमस्ते देवां महा अनन्तरं षष्टि षष्टि अपि देवाम्बः एव अस्तु अत्र बहुवचने वः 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 इति तृतीया विभक्ति चतुर्थी षष्टि अपि खलु अत्र प्रसङ्गः प्रसङ्गम् उद्दिश्य वः इति अस्ति द्वितीयविभक्ति किमर्थं द्वितीयविभक्ति देवाः देवाः युष्मान् भावयन्तु देवाः युष्मान् वा वः भावयन्तु भावयन्तु भवान् तु भावयितवान् देवान् इदानीं देवाः भवन्तं युष्मान् भावयन्तु इति अस्तु वः युष्मत्शब्दः द्वितीयविभक्ति बहुवचनम् अनन्तरं शारदा देवाः भावयन्तु सन्धिकार्यमस्ति देवाः भावयन्तु गुणगुणेषु सन्धि अस्तु अस्तु सन्धि परस्परं भावयन्तः परस्परं परस्पर परस्परं नामपदं परस्परं नामशब्दं परस्परम् इति अव्ययं वा तत्र अव्ययम् अव्ययम् ओके अव्ययमेव अस्ति परस्परम् इति भावयन्तः गेन् भावयतु भावयत् भावयन्तः भवान् भवन्तौ भवन्तः भगवान् भगवन्तौ भगवन्तः भावयान् भावयन्तौ भावयन्तः पठन् बालकः पठन् दूरदर्शनं पश्यति बालकः पठन् बालकौ पठन्तौ बालकाः पठन्तः शत्रुप्रयोगं शत्रुः मास्तु शत्रु न पुनः वदतु अत्र तु भगवान् इति दोषः उदाहरणे दोषः अस्ति तत्र तु किं भगवान् अत्र तत्र तत्र किं तत् अत्र शत्रु अत्र तु तव तु प्रत्ययः इति अस्ति तव तु भगवत् भगवत् तव तु अत्र शत्रु भगवन् भगवन्तौ न भावयन् भावयन्तु भावयन्तः भावयन् भावयन्तौ भावयन्तः अतः तत्र भावयन्तः भावयत् प्रातिपदिकं भावयत् प्रातिपदिकं प्रथमा विभक्तिः बहुवचनं बहुवचनं श्रेयः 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 श्रेयौ श्रेयाः अकारान्त श्रेयः श्रेयः अत्र तु द्वितीया विभक्ति अस्ति किम् इत्युक्ते भवती श्रेयः प्राप्नोति भवती श्रेयः प्राप्नोति अतः द्वितीयविभक्तिः एव अत्र प्रातिपदिकं किं श्रेयः श्रेयस् श्रेयस् सकारान्तपुल्लिङ्गं वा अत्र पुल्लिङ्गं प्रायः सकारान्त सकारान्तपुल्लिङ्गं श्रेयशब्दं नपुंसके इति चिन्तयामि
श्रेयस श्रेयस पुल्लिंगे अस्ति पुल्लिंगे अस्ति महोदय श्रेयान श्रेयांसौ श्रेयांसः पुल्लिंगे अस्ति किन्तु नपुंसकलिङ्गे लिङ्गे अपि अस्ति तस्य रूपाणि नपुंसकलिङ्गे अपि अस्ति श्रेयः श्रेयांस श्रेयसी श्रेयांसि श्रेयः श्रेयांसि यथा मनस् श्रेयः श्रेयसी मनस् तपस्तथा अत्र प्रायः अत्र अत्र नपुंसकलिङ्गे एव भवति नपुंसकलिङ्गे रूपाणि कानि सन्ति महोदय श्रेयः श्रेयसी श्रेयांसि श्रेयः श्रेयसी श्रेयांसि श्रेयांसि पुल्लिङ्गे श्रेयान् श्रेयांसौ श्रेयांसः श्रेयांसं श्रेयांसौ श्रेयांसः श्रेयसा श्रेया श्रेयोभ्यां तथा एवं वा क्षम्यताम् ओजस् इति शब्दवत् मास्तु वा तत्र श्रेयाः इति न श्रेयः न भवति श्रेयांसः नचिकेतस्वत् नास्ति अत्र नचिकेतस् नचिकेताः नचिकेतसौ नचिकेतसः इति तत्र किन्तु अत्र तु श्रेयः विशेषशब्दः अस्ति अस्तु नपुंसकलिङ्गं श्रेय शब्दः श्रेयः श्रेयसि श्रेयांसि श्रेयः श्रेयसि श्रेयांसि श्रेयः द्वितीयवचनं प्रातिपदिकं किं शारदा भगिनी श्रेयः शब्दः श्रेयस् द्वितीयाविभक्ति एकवचनम् अस्तु सुनीता परम् श्रूयते अस्तु परम् इति किम् अव्ययं वा तत्र विशेषणम् अस्ति परम् अवाप्स्यत परम् इति Is it an adjective? Avyayam. Not avyaya. Avyaya. Not avyaya. Para. Ditya vibhakti eka vachanam va? Yeah. Pareshu ityadi asti. Shreyaha, right? Param shreyaha. Param shreyaha. Aam, param shreyaha. Ataha? Adjective, visheshanam. Para iti tasya lingam kim? Napu. नपुंसकलिङ्गं सम्यक् अत्रापि श्रेयस् अपि अत्र नपुंसकलिङ्गं परं प्रश्नः अस्ति जयकुमार महोदय परं शब्दस्य वेन् वी से गुरु ब्रह्म गुरुर्विष्णुः इस् इट् परं ब्रह्म आर् परब्रह्म अत्र परं ब्रह्म गुरुब्रह्म गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्म परं ब्रह्म इति तत्र महोदय ममापि एषः एव प्रश्नः आसीत् अहम् अत्र एकं संस्कृतभारत्याः शिक्षकं पृष्टवान् सः अवोचत् द्वौ अपि द्वे रूपे अपि साधु एव परब्रह्म तत्र समासः अस्ति परं ब्रह्म तत्र नास्ति अतः विकल्पेन द्वौ अपि शुद्धौ एव विकल्पेन इत्युक्ते तत्र द्वितीये पक्षे परं ब्रह्म इति सो तत्र समासः नास्ति इति वदति खलु भवान् समासः नास्ति If it is two words, then it is Param Brahma, I guess, right? And if it is one word, if it is Param Brahma. If we say it without a gap, we can say Param Brahma. Param Brahma iti samasaya, samasaru. Param Brahma iti kte atatra dvau shabdau staha. No chete eka. The saha itope ekam avachat yate परब्रह्म वा परं ब्रह्म वा तत्र छन्दस् न भिद्यते
आम् अतः द्वौ अपि साधु एव तत्र. वेङ्कटरामन् महोदय अवाप्स्यत लिङ्ग अवाप्स्यत लङ् लङ् लकार अवाप्स्यत अवाप्स्यत पट लट् लकारे किं पट दातु लट् अवाप्स्यति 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 मास्तु मास्तु पट् पट् दातु पठति पठतः पठन्ति पठति पठतः पठन्ति अनन्तरं पठसि पठसि पठतः पठत पठत इदानीं लृट् लकारे किं पट् धातोः पठिष्यति पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यतः पठिष्यत पठिष्यथ पठिष्यथ पठिष्यत पठिष्यथ इदानीं पश्यतु अवाप्स् अवाप् इति धातु अवाप्स्यसि अवाप्नोति अवाप्नुतः अवाप्नुवन्ति अवाप्नो अवाप्नोषि अवाप्नुतः अवाप् अवाप्नुथ इदानीं ऋट्लकारे किम् अवाप्स्यति अपाप्स्यसि अवाप्स्य अवाप्स्यति अवाप्स्यसि अवाप्स्यतः अवाप्स्यत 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 सम्यक् धातु किम् अवपूर्वकम् अवपूर्वक आप् मध्यमपुरुष एकवचनं प्रयोगः कर्तरिप्रयोगः एव अनन्तरं आत्मनेपदि वा परस्मैपदि वा परस्मै एव मध्यमपुरुषः बहुवचनम् अतः के अवाप्स्यथ के अवाप्स्यथ न के अवाप्स्यत के पठत के पठिष्यत देवान् अपि मनुष्यः यूयं यूयं यूयम् अवाप्स्यत अवाप्स्यसि पठसि इत्युक्ते कः पठसि त्वं पठसि एव खलु अत्र यूयम् अवाप्स्यथ अस्तु यूयम् अवाप्स्यथ अवाप्स्यत इदानीं सर्वेषां शब्दानां अर्थाः विवरणं जानीमः खलु अस्तु इदानीं पश्यतु देवान् भावयत अनेन ते देवा भावयन्तु परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ अस्तु भाग्य अनन्तरं किं कुर्मः No, I think breaking into sentences. Vakya vibhaga. Vakya vibhaga. Vakya vibhaga. Devan bhavayata anena. Atrikim. Devan bhavayata anena is one. And then te devah bhavayantu vaha is another. Samyak. Uh-huh.
anantaram the rest can be one parasparam bhavayantah shreya param avapsyata the whole thing parasparam bhavayantah shreya param avapsyata samyak anantaram first one vakya vibhagah bhavati idane akanksha ityadi asti kalu aksha akanksha प्रथमं वाक्यं किं देवान् भावयतान् अनेन ते सॉरी देवान् भावयत अनेन प्रथमं वाक्यं किं भावयत इज अ क्रियापदं के भावयत देवान् के भावयत के वा कः भावयत वा किम् अत्र तत्र लोट् अस्ति खलु भावयत इति लोट् के भावयत मध्यमपुरुषः लोट् अस्ति भावयत मध्यमपुरुषः यूयम् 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 देवान् देवान् भावयत अनेन अनेन यज्ञेन अनेन यज्ञेन देवान् भावयत सम्यक् अनन्तरं ते ते वाह भावयन्तु वाह भावयन्तु इति क्रियापदं ते देवाः वाह वह युष्मान् इत्युक्ते युष्मान् भावयन्तु भावयन्तु सम्यक् ते देवाः युष्मान् भावयन्तु हैवर्त् महोदय परस्परम् अस्तु अवाप्स्यथ यूयम् अवाप्स्यथ किम् अथवा कः यूयम् यूयम् परस्परं भावयन्तः परस्परं भावयन्तः परं श्रेयः अवाप्स्यथ च परं श्रेयः अवाप्स्यथ अवाप्स्यथ सम्यक् यूयं परस्परं भावयन्तः भावयन्तः सन्तः भावयन्तः सन्तः वैल् वर्शिपिङ्ग् देम् यु विल् गेन् द ग्रेटेस्ट् श्रेयस् मोक्षः इति सम्यक् अनन्तरं किमपि अस्ति वा शेषः वदतु न श्रूयते तात्पर्यं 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 तात्पर्यः कः तत्र सजीव महोदय आङ्ग्लभाषायां वदतु आङ्ग्लभाषां वदतु प्रथमं तात्पर्यं कृष्ण स्किपिङ्ग् मी जयकुमार फॉर सेकंड टाइम ओह सेकंड टाइम आई स्किप्ड यू भवती एव वदतु भवती एव वदतु सामान्यार्थ भवती संस्कृतभाषायां वदतु तात्पर्यः कः संस्कृतभाषायां सरलमेव अस्ति पश्यतु तात्पर्यः आङ्ग्लभाषा वदतु प्रथमं बेसिकली श्रीकृष्णः सेयिङ्ग् टु अर्जुन दट् इफ् यू प्रे गाड्स् इन् द फार्म् आफ् यज्ञ दे विल् ब्लेस् यू इन् रिटर्न् एण्ड् म्यूचुअलि परस्परं यू विल् फेवर् ईच् अदर् लैक् यु नो यु विल्
title runs. Basically, he's trying to explain that is this mutually kind of symbiosis helps in maintaining the cycle. So worship each other mutually, and if you do that, and they favor you, you pray to them, they will favor you, and their thus, you know, like you will help each other. And that means achieve, right? Param Shreya Avapsyate. What is that? Param Shreya would be the final goal. Ultimate betterment. Ultimate goal. Or not betterment. It would be like ultimate. Good. Good. Yeah. Yes. Shreyas would be good, right? Param Shreya Avapsyate. Param Purushartha Asti. Param Purushartham Avapsyate. Prapnuvanti prapsyatha yuyam yuyam no obtain Krishna kim vadati yuyam iti you all and for bhavayantu is nourish a better word than worship or bhavayantu mastu bhavayantu iti aradayantu yeah pray that's what it. Worship please aradayantu worship in the form of yajna through yajna in the form of yajna through yajna by yajna spirit samyak bhavayami also means to love bhavayami bhavayantu gopala bhavayami yeah but in this context it is to worship atra भावयामि तस्य अन्यः अर्थः अस्ति कल्पयामि और इमेजिन कल्पयामि इति चिन्तयामि ऊहामि इमेजिन ऊहे सम्यक् अतः तत्र अत्र एकादशं श्लोकम् इदानीं वयं परिशीलितवन्तः देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यत अस्तु प्रोपिशियेट् द डेटीस् वित् दिस् यज्ञ मे दोस् डेटीस् प्रोपिशियेट् यु appreciating one another you shall gain the highest good namely moksha astu agre gachamah va samaya kaha tatra columbus nagare anim सपाद दशवाद सम्यक् अस्तु सजी महोदय इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञ भाविताः तयदत्तान प्रदायै भो ये भुङ्क्तेस्तेन एव सः अस्तु इष्टान् पदच्छेदः इष्टान् भोगान् हि वः देवाः दास्यन्ते यज्ञभाविताः तैः दत्तान् अप्रदायेभ्यो भुङ्क्ते तेन bungte is it like stena oh stena I was thinking it's akara
संदीप महोदय अग्रे तई इष्टान भगवान इदानीं किं कुर्मः इष्टान क्षमतां इष्टान भोगान् इष्टान द्वितीय विभक्ति बहुवचनम् इष्टान भोगान् भोगान् अपि द्वितीय विभक्ति लिंगम के पुल्लिंगम भोगः भोग भोगौ भोगः हि इत्युक्ते अव्यय अव्यय वह वह युष्मन् युष्मान वह द्वितीय विभक्ति युष्मत् शब्दः द्वितीय विभक्ति बहुवचनम् पुल्लिंगः वह देवाः वह दास्यन्ते अस्तु वह दास्यन्ते पश्यामः द्वितीय विभक्ति वा चतुर्थी वा इति चतुर्थी वा भवितुम् अर्हति वा तत्र तत्र देवाः दास्यन्ते आमामां महोदय समीचीनं दास्यन्ते अतः तत्र चतुर्थी विभक्ति बहुवचनं क्षम्यतां देवाः प्रथमा विभक्ति बहुवचनं दास्यन्ते ददाति दास्यन्ते दाधातु आत्मनेपदी रूपं लुट्लकारः प्रथमपुरुषः बहुवचनं प्रथमपुरुषः बहुवचनं दास्यन्ते अत्र प्रयोगः प्रयोगः कर्तरी प्रयोगः कर्तरी भाविताः इति तस्य किं रूपम् अस्ति तत् किमपि वक्तुं शक्नोति वा क्रीडागमः इति अस्ति तत्र अस्ति भावितः अनन्तरं न श्रूयते तैः तत् शब्दस्य तत् वा तत्शब्दस्य तृतीया विभक्ति बहुवचनं तृतीया बहुवचनं सम्यक् तैः लिङ्गं लिङ्गं किं पुल्लिङ्गं पुल्लिङ्गमेव किमर्थं पुल्लिङ्गं
sahataute sahataute sah pratama vibhakti sahataute napumsakalinge kim tatte tani tante tan tena tabhyam taihi napumsakalinge api taihi eva khalu aam atra devan iti it's referring to the devaihi devaihi taihi devaihi 3,33 right not 3,1 3,3 tai dattan dattan what is that dattan tritiya napumsakam kim napumsakam pratipadikam kim dattah किमर्थं लेप प्रदाय उपसनाय इट इज देयर इज अ उपसर्ग प्रदा प्रदा इति कस्य लेबन्त कस्य लेबन्त अस्ति कस्य प्रातिपदिकस्य लेबन्त प्रदा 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 लेप प्रदा लेप प्रदा तत्र किमपि उपसर्ग अस्ति वा आ दा धातु प्रदा प्र पूर्वक दा धातु दा दा प्लस लेप किम अस्ति वा तत्र दा लेप अस्ति दा दा धातु हो तत्र किम धानियम तत्र त्वा इति दत्त्वा दा दत्त्वा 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 किन्तु अत्र प्रदा इति अस्ति उपसर्गस्य उपसर्ग अस्ति तत्र वर्तते अतः प्रदा लेप सम्यक प्रदाय अप्रदाय अप्रदाय अप्रदा अ प्रदा लेप अतः तस्य विभक्ति ही का शारदा भगिनी सर तस्य विभक्ति ही तृतीया विभक्ति ही प्रदा प्रदाये अप्रदाय शब्दस्य विभक्ति ही प्रदाय प्रथमायेव अव्ययमस्ति महोदय अव्ययमस्ति अव्ययमस्ति प्रप्रदाय शारदा अव्ययं वा प्रथम विभक्ति वा अव्ययम् I don't know. Dattva, dattva, iti shabdasya. Dattva, avyaya. Dattva, avyaya. Pradaya. Avyaya, okay, okay. Okay. Astu. Da, lyap. Jai Kumar Mahodaya, is there any way we can remember which one are the avyaya krudanta forms? Yeah. Having done dattva iti avyayam sir va and tumon tvantaha lyapantaha ya tumantaha tumon tumantaha te sarve avyaya kalu balakah patitum vidyalayam gacchati patitum iti avyayam so we just get used to it so there is no just some of these suffixes are avyaya mahodaya smakam kim parichaya pustake pratame adhyaye asti chatu shlokah tatra vadatu yasya shashti chaturthi cha vihasya cha vihaya cha yasyaham cha dvitiya syat dvitiya syamaham katam patra api vihaya iti apradaya ita chaturthi
जानामि जानामि यत् प्रत्ययः या तत्तु बहु साधु अस्ति भो तस्य अहं कथं तस्य विवाहं करोमि इति विहाय रामाय इति विहाय चतुर्थी विभक्ति प्रदाय चतुर्थी विभक्ति एकवचनं सम्यक् प्रदः तत्तपि साधु एव प्रदः अस्ति प्रकर्षेण ददाति इति प्रदः प्रदः विष्णुः प्रदः प्रकर्षेण ददाति वरदः प्रदाय प्रदाय नमः ॐ प्रदाय नमः तदपि साधु वरप्रदाय नमः वरप्रदाय नमः अतः वरदाय नमः तदपि साधु अतः अप्रदाय अत्र गमन्तः अस्ति सम्यक् सम्यक् वेङ्कटरामन् महोदय बहुवचनं बहुवचनं चतुर्थी यः यः प्रातिपदिकं प्रातिपदिकं एकवचनं लिङ्गं लिङ्गं पुल्लिङ्गमेव सम्यक् भुङ्क्ते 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 आत्मनेपदिकं आत्मनेपदिकं सम्यक् भुजदातु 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 ओके सम्यक् भुङ्क्ते पश्यामः विशेषरूपम् अस्ति अत्र कुत्रापि भुङ्क्ते इति पश्यामः भुङ्क्ते भुजदातु भुज् कौटिल्ये भुज् बालन अभ्यवहारयोः पश्यामः रुधादि सप्तमः गणः पश्यतु अत्र उभयपदी अस्ति उभयपदी चित्रं दृश्यते वा अत्र पश्यतु यः पुरुषः भुङ्क्ते भुङ्क्ते भुञ्जाते भुञ्जते इत्यादि भुङ्क्ते प्रथमपुरुषः एकवचनं पुरुषः एकवचनम् अस्तु पश्यामः एक प्रश्नः अस्ति जयकुमार महोदय भुज् धातु हौ डिड् वि गेट् द ङ् एण्ड् द क इन् बिट्वीन् लैक् हौ डु वि रिमेम्बर् दट् वी हेव् टु एड् दिस् लैक् इस् देर् अ वे टु रिमेम्बर् लैक् भुज् इस् द धातु राट् हौ डिड् इट् चेञ्ज् गेट् टु एक्स्ट्रा लेटर्स् इन् बिट्वीन् लैक् द पुङ् ते लैक् ते ऐ केन् अण्डर्स्टाण्ड् द प्रत्यय बट् द इन् बिट्वीन् लेटर्स् हौ डिड् देट् कम् So we have to, is it Sanskritam iti Deva Bhasha? So they were talking, we have to blame all these Indras and all these people.
why you are creating all these ganas, saptama gana iti. That is the base. It's based on the gana. Buju. Bujati. Bujati would have been so nice. No, no, I want to know, like, I know we cannot change it for us, but how did it come? Like, you know, like, when do we add it? When do we not add it? Like, you know, like, suddenly it is there and we always remember special forms, but everything is becoming special forms now. Like, I don't think so. I mean, you are the only person who is saying it. Nobody else is saying it. If everybody is saying all forms. I am, Imam, Iman, Imam, Enam. All these forms, everybody is remembering. What is the problem? No, no. But like, you know, like there will be additional words and then sometimes suddenly it changes. Like, when we remember it, it doesn't become easy. So, Devaha, they want to show who they are. You just take them for granted, then suddenly they come up with something like that. Okay, take this, deal with this. There is no rule or rhyme or anything. They can just add and rules are there. Rules are so saptama gana. That's why gana. That's why there are 10 ganas. Sanskrit Vashayam. Dhatoho. Dasha gana hasan. So each gana declines differently. This is precisely the reason. Because the language had these forms, there was a need to divide it into so many ganas, so many different types of verbs. So shaknoti. The only thing I remember is the pratyaya that we have and the vikarana pratyaya for some of the ganas I remember, but I don't know anything else apart from that. So. Yeah. So bhunte. So we have to find out exactly how this form, how it, Pashamaha, we can even check. Yeah, if we learn Paninian grammar, then we can get to all this. Right. So there is all this. Not the grammar from Panini that we are learning? Yeah, it is. If you learn Ashtadhyayi or Laghu Siddhanta, you can get to this. Bhukti. Yeah. Oh, cannot be noted right now. Kimartam. I think this is to just keep us grounded, just when we know a little bit. It's more forms. Bhojanam comes from Bhunte. I cannot. Bhojanam. Bhunakti. Bhunakti. So you can say, why? How come Bhuj becomes Bhunakti? Why not Bhujati? True. So Bhuj, Lat Lakaraha. Pashyatu, Chitram Dushyateva? Bhuj, Lat as the Ekanamsha. Asa. Bhuj latte. Anantaram. Prathama vibhakti ekavachanam tip. Ti. Tip. Anantaram kim? Tip ti. Atra pashyatu. Atra rudadibhyah shnam. So rudadibhyah. For these dhatus, samanta gana dhatus, there is a gana vikarana pratyaya called shnam. Shnam comes. So bhuj becomes bhunaj. Bhunajiti parivartate. Bhunajiti anantram kim? Bhunajiti atra chohkuhu. Chohkuhu. Atra chakara varga varnanam. Varnanam. Kavargaha iti parivartate. Atra tatra jakarasya gakaraha adeshaha. Bhunak bhunag anantram bhunagti. Kimartam bhunakti? Tatra yadi varnasya paravarnaha khar varnaha asti tarhi tasya varnasya bhunakti. So the ga became ka because chartvam atah tasya gakarasya kakaraha bhavati gunakti. That's the rule. Oh. So karicha, chokuhu. Not familiar with these. Rudadibhyah shnam. Like this, you have to remember all the sutras. This is what we sat and studied in the ashram for 2 years, 3 years. Okay. Every day. So you have to become an engine. Rudadibhyah shnam. Hayavad Mahode, Bhavan api Paninim patativa. Kinchit Tatra Tilak Rao Mahodayasya
कोर्स आसीत् रोमा लैब्स तदा हम भागम उढवाम तत्र अष्टाध्यायी प्रवेशः इति सः पाठितवान् अहमपि तत्र आसम् सम्यक् आसीत् तत्र मम मित्रमेकम् अस्ति बेङ्गलूरुनगरे अमेरिकादेशे अपि अस्ति सः एव तिलक् महोदयं पृष्ट्वा पृष्टवान् किञ्चित् सरलतरविधिया पाणिनि अष्टाध्यायीं कथं जनाः पठितुम् इच्छन्ति सरलतया किञ्चित् डायग्राम्स् चित्राणि द्वारा इति सः उक्तवान् अनन्तरम् एव सः तस्य पुस्तकं लिखित्वा सो वी पेड् फार् हिस् बुक् पब्लिशिङ्ग् हिस् बुक् अवर् आर्गनैजेशन् स्पान्सर् इट् सो तत्र It's interesting though. I mean, I wish I know all this, but it's very nice. There is a logic to it. Samyak evameva. Astu. Bhunkte iti kim? Bhagya? Bhunkte... Bhagya va? Kaha vaktum chati ganin? I don't know. Which one was it? Venkatraman. Venkatraman Mahodaya. Sunita didn't go up. Oh, Sunita. Sunita also is there. Okay. Kadam satikriya pa? अस्तु श्रूयते वा एकवचनं किम् उक्तवान् भोः भुङ्क्ते भुज् दातु भुज् दातु एकवचनं एकवचनं प्रथमपुरुषः एकवचनं लकार भुज् दातु प्रथमवचनं तत्र आत्मनेपदी इत्यादि अस्ति खलु आत्मनेपदीरूपं प्रयोगः कर्तरि वा कर्मणि वा कर्तरि एव कर्तरि आक्टिव् वाय्स् अस्तु अग्रे लकारः लट्लकारः अस्ति ओ लट्लकारः एकवचनं इति किं एव एव अव्ययम् सः सरिता भगिनि सः तत् शब्दः परं तद् तत् शब्दः पुल्लिङ्गः मा विभक्ति एकवचनं प्रथमविभक्ति एकवचनं सम्यक् सम्यक् इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः अत्र देवाः इति प्रथमविभक्ति अस्ति सेना इति किं सम्यक् प्रथमविभक्ति एकवचनम् अत्र प्रथमविभक्ति अस्ति अनन्तरं इष्टान् भोगान् तत्र किं द्वितीयाविभक्तिः वः वः द्वितीया वा किं चतुर्थी वा चतुर्थी चतुर्थी अस्तु दास्यन्ति यज्ञभाविताः
तैहि दत्तान तैहि तृतीया विभक्ति तैहि तृतीया विभक्ति अनन्तरं दत्तान तृतीया विभक्ति एभ्यः चतुर्थी प्रदाय एभ्यः यो यः अत्र किं दत्तान् इति द्वितीयाविभक्तिः अप्रदाय एभ्यः एभ्यः चतुर्थी वा चतुर्थी यः यः प्रथमाविभक्ति भुङ्क्ते स्तेन अस्तु अस्तु अन्वयं कुर्मः वा कति कति वाक्यानि सन्ति अत्र कति वाक्यानि सन्ति भाग्य प्रायः द्वे द्वे वाक्य द्वे वाक्ये स्तः अस्तु प्रथमं वाक्यं किम् इष्टान् भोगान् हि वः देवाः देवाः दास्यन्ते यज्ञभाविताः यज्ञभाविताः देवाः फर्स्ट् लाइन् इज़ वन् सेंटेंस यज्ञभाविताः देवाः यज्ञभाविताः देवाः दास्यन्ति यज्ञभावाः भाविताः देवाः दास्यन्ति किं दास्यन्ते कान् दास्यन्ते इष्टान् भोगान् इष्टान् भोगान् हि दास्यन्ते इष्टान् भोगान् हि दास्यन्ते केभ्यः दास्यन्ते कस्मै दास्यन्ते वः दास्यन्ते अथवा अत्र यज्ञभाविताः देवाः वः इष्टान् भोगान् हि दास्यन्ते साधु वा एतत् दास्यन्ते अनन्तरं यज्ञेन आराधिताः देवाः देवगण देवगणाः देवाः युष्मभ्यम् इष्टान् भोगान् इष्टान् पदार्थान् हि दास्यन्ते अनन्तरं हैवर्ट् महोदय यः अत्र यः यः भुङ्क्ते यः यः भुङ्क्ते यः भुङ्क्ते एकनिमिषम् यः भुङ्क्ते यः भुङ्क्ते यः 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 किं भुङ्क्ते यः तैः दत्तान् अप्रदाय भुङ्क्ते यः दत्तान् भुङ्क्ते यः दत्तान् भुङ्क्ते यः दत्तान् भुङ्क्ते यः कैः दत्तान् तैः दत्तान् भुङ्क्ते तैः दत्तान् भुङ्क्ते तैः दत्तान् किम् अकृत्वा अथवा कथम् किम् अकृत्वा भुङ्क्ते अप्रदाय भुङ्क्ते अप्रदाय भुङ्क्ते अप्रदाय भुङ्क्ते कस्मै कस्मै अप्रदाय एभ्यो एभ्यः अप्रदाय एभ्यः अप्रदाय भुङ्क्ते एभ्यः अप्रदाय भुङ्क्ते ते ते कीदृशानि भवन्ति कीदृशाः भवन्ति सः सः स्तेनः एव स्तेनः एव
सहस्येनः एव महोदय अत्र एभ्यः इत्युक्ते देवेभ्यः वा आम् परन्तु देवाः एव ददति पुनः दातव्यं वा न अवगच्छामि आम् आम् पुनः तेभ्यः अस्मान् अस्माकं प्रार्थनां दातव्यं खलु That's what the previous verse said, right? Previously, this was asmakam prarthanam, asmakam kim datavyam. Parasparam. Param shreya. Asmakam prarthanam neva. Devan bhavayata nena. Te deva bhavayantuva. So our prayers. अस्माकं प्रार्थनान् अस्माकं प्रार्थनां दातव्यम् अनन्तरम् अस्माकं कर्म अपि धर्मकार्याणि दातव्यं स्वधर्मे किं दातव्यं हरद् महोदय अस्माकं प्रार्थनां दातव्यम् अस्माकं स्वधर्मान् दातव्यम् स्वधर्मकार्यान् दातव्यं यज्ञे हविस्रूपेण दातव्यम् पितरः सन्ति तेभ्यः दातव्यं प्राणिनः सन्ति तेभ्यः दातव्यम् इत्यादि तत्र अप्रदाय अस्ति अतः तत्र इति शब्दस्य वर्णस्य कः प्रयोजनम् अप्रदाय इत्युक्ते दत्त्वा प्रकर्षेण दत्त्वा पुनः दत्त्वा अप्रदाय प्रकर्षेण अदत्त्वा इत्युक्ते किम् न ददाति अप्रदाय इत्युक्ते ददाति यदि अतिथिः गृहम् आगच्छति तस्मै किमपि न ददातु अनन्तरं भवानेव भुङ्क्ते तस्य कर्म तस्य फलं किं तस्य कार्यस्य फलं किम् अतिथिभ्यः अप्रदाय किमपि कार्यं करोति चेत् तस्य पापकर्म एव पापमपि पापफलमेव किल तर्हि इष्टान् भोगान् अप्रदाय यः भुङ्क्ते तस्य किं भवति इति श्रीकृष्णः वदति अत्र अवगतम् अधुना स्तेन इत्युक्ते इत्युक्ते किम् अत्र पर्यायशब्दः कः चोरः चोरयति लुण्ठकः सः चोरयति देवः तु सर्वेभ्यः जनेभ्यः ददाति तान् भोगान् सः एव भुङ्क्ते सः एव अनुभवं करोति सः एव स्वीकरोति सः एव अश्नाति खादति अतः सः स्तेनः इति भगवान् श्रीकृष्णः वदति जयकुमार् महोदय इन् द एग्जाम् वेन् वी डू अन्वया वी डोण्ट् डू वी हाव् टु डू एव्री स्टेप् ओर् तत्र द्रष्टव्यं परिचयस्तरे सरल रीति एव अस्ति प्रायः तत्र चत्वारः अंशाः सन्ति परिचयस्तरे दट् प्रोबब्लि सन्दीप् महोदय केन् रिव्यूट् देन् ओन्लि फोर् स्टेप्स् वि हव् डन् अड्वान्स्ड् अन्वय वि हव् डन् द अन्वय दट् दे टीच् इन् शिक्षा सो तत्र सो इट्स् बि फेर्लि स्ट्रेट् फार्वर्ड् प्रायः तत्र So we can reorder it in our head and then we can write the final form, right? We don't have to do this step. Atra vakya vishleshanam asti anantaram
प्रतिपदार्थः प्रतिपदार्थः इवन संधि संदेहे नामापि लिखितुं न आवश्यकं न आवश्यकं तत्र पदविभागः प्रतिपदार्थं अन्वय तात्पर्यं दीस आर द ओन्ली फोर थिंग्स समयः अस्ति चेत् अहं प्रतिपदार्थम् इवन् प्रतिपदार्थं वास् नाट् देयर् राइट् पदविभागः अत्र अस्ति नवाशीतिः पृष्ठे लिखितमस्ति पदविभागः इत्युक्ते पदच्छेदः प्रतिपदार्थः इत्युक्ते वाक्यविश्लेषणम् इन् इङ्ग्लिश् आङ्ग्लभाषायाम् अनन्तरं तात्पर्यम् इवन् अन्वय दे नाट् आस्क् No, they're not asking Anvaya? Okay. Anvaya iti na drishyate. Oh, then it is much more easier. Agrimastare eva. The third one was Anvaya, right? No? That's what I thought. Anvaya and then Tatparya. Anvaya asti. Atra Anvaya asti. Chatur Navatihi. Chatur Navatihi Prishti asti. Tatra Anvaya api asti. Padavibhagaha. Anvaya. They do Anvaya right away. So normally we do Anvaya later. अन्वयः प्रतिपदार्थः पदविभागः सो वाट् वि डू इस् दिस् पदविभागः वाक्यविश्लेषणम् अथवा प्रतिपदार्थः अनन्तरम् अन्वयः तात्पर्यम् अवगतं वा पदविभागः प्रतिपदार्थः अथवा वाक्यविश्लेषणम् पदविभागः अथवा पदच्छेदः प्रतिपदार्थः अथवा वाक्यविश्लेषणम् अनन्तरम् अन्वयः अन्ते तात्पर्यम् आङ्ग्लभाषायां तात्पर्यं लिखतु अर्थः अपि आङ्ग्लभाषायां अर्थः इति अत्र नास्ति लिखितुं शक्नोति अतः अपि आङ्ग्लभाषायां प्रतिपदार्थ इस् वाक्यविश्लेषणं बेसिकलि विभक्ति इस् डेफिनेटली No. No, not vibhaktis. They don't even ask vibhaktis. That's what we're doing. So yeah, you can do it. They may not ask for it, but you can do it. So your anvaya becomes easy. Mm. Yeah, we can do it. Yeah, sure. So maybe we should take a look at what the Parichaya books have, right? Parichaya books sarvada, sarvatra, evameva asti. So probably Sandeep Mahodaya can review that. Maybe a couple of examples. बुक् प्रेषितवन्तः वा ओ ते प्रेषितवन्तः इति मन्ये न प्राप्तं वा भवान् न अद्यपर्यन्तं न प्राप्तवान् एवं वा अस्तु तत्र अखिलमहोदयं वदामः पृच्छामः It is dispatched. It is on the way. We should get it soon. Maybe hopefully this week. We'll see. For exam, you will get. We can go to school with the new book once we get it. Sharda, that was cute. Sharda ji, sorry. Yeah, I didn't touch the new book. I'm reading only with the old book. I don't want to spoil it. It's okay if you don't get the books you're telling us. Sentimental value. It's like it is like when you were in school, right? You don't want that new smell to go away. That kind of feeling. Yeah. Yeah, preserving it. Brown cover. Sammik. Art today's children. Katam prachariti mahodaya, Sandeep mahodaya, bhavatah abhyasa vargah. सम्यक् अस्ति अधुना केचन बिन्दवः अवशिष्टाः यथा चाटुश्लोकः व्यावहारिकशब्दाः अनन्तरं कथा अवशिष्टा अधुना प्रश्नपत्रस्य पुनरवलोकनं करणीयम् अस्ति अस्तु अस्तु सम्यक् तर्हि मम समीपे प्रश्नपत्राणि नास्ति महोदय
गूगल ड्राइव मध्ये अस्ति संदीप महोदय गूगल ड्राइव मध्ये अस्ति गूगल ड्राइव मध्ये रेफरेंसेस फोल्डर अत्र अस्ति एवं वा आमा रेफरेंसेस फोल्डर अस्तु आमा तर्हि परिचय पुस्तके अपि प्रायः एकं वा अनन्तरं तस्य भिन्नः अपि तत्रापि प्रायः अनेके अनेकानि पत्राणि सन्ति ड्रैव् मध्ये सन्ति पश्यतु ड्रैव् तः स्वीकरोमि मम समीपे मराठ्याम् अस्ति पुस्तकम् अतः क्लेशः भवति पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम अस्तु धन्यवाद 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 धन्यवाद।